सुप्रभातं सर्वेभ्यः छात्रेभ्यः। अद्य वयं गुणसन्धिं पठामः। सवर्णदीर्घसन्धेः अनन्तरं वयं गुणसन्धिं पठामः। गुणः गुणः सन्धिः। भवन्तः जानन्ति एव, वयं स्वरसन्धीन् पठन्तः स्मः। सन्धयः त्रिप्रकारकाः सन्धयः सन्ति। ते स्वरसन्धयः, व्यञ्जनसन्धयः एवं विसर्गसन्धयः इति। तत्र वयं प्रथमं तावत् स्वरसन्धीन् पठन्तः स्मः। स्वरः एते सन्ति, स्वराः सन्ति। एतेषु अस्माभिः सवर्णदीर्घसन्धिः अधीता। समानौ वर्णौ यदा भवतः, अर्थात् अवर्णस्य अवर्णः समानः, इ वर्णस्य इ वर्णः समानः, उ वर्णस्य उ वर्णः समानः, यदानीं समानः वर्णः भवति चेत् तदानीं किं भवति? सवर्णः दीर्घत्वं प्राप्नोति। तदानीं सवर्णदीर्घसन्धिः इति अस्माभिः ज्ञातम् आसीत्। परन्तु अद्य असवर्णे अर्थात् गुणसन्धिः भवति। अर्थात् अ अथवा आ वर्णः इ अथवा इ वर्णेन यदा मिलति तदानीं किं भवति? एत्वं प्राप्नोति। अ अथवा आ वर्णः लिखामि, पश्यन्तु। अ अथवा आ वर्णः यदा इ अथवा इ वर्णेन मिलति चेत् एत्वं प्राप्नोति। तत् कथम् इति वयं पश्यामः। प्रथमम् ए अ वर्णं स्वीकुर्मः। अ अधिकम् इ। इ वर्णः भवति चेत् ए भवति। उदाहरणं पश्यामः। अत्र उदाहरणं गज। गज इत्यत्र अवर्णः अस्ति। अधिकम् इन्द्रः। गज अधिकम् इन्द्रः। अ प्लस् इ, अ अधिकम् इ भवति। यदि एतयोः स्थाने किं भवति? ए भवति। कथम् इदानीं? गज् अधिकम् अत्र इ गतं द्रः। गज् अधिकम् ए अधिकं द्रः। ज प्लस् ए किं भवति? जे। किं भवति? ज प्लस् ए जे। किं भवति? गजेन्द्रः इति भवति। गज प्लस् इन्द्रः गजेन्द्रः। एवमेव सुर अधिकम् इन्द्रः सुरेन्द्रः। देव अधिकम् इन्द्रः देवेन्द्रः। अवगतम्? एवमेव मम अधिकम् इच्छा। मम अधिकम् इच्छा किं भवति? ममेच्छा। एवम् अ अधिकम् इ भवति। एतदेव द्वितीयं पश्यामः। अ अधिकम् इ। अ अधिकम् इ किं भवति? अत्र राजा अधिकं
ईश्वरः राजा अधिकम् ईश्वरः किं भवति राजेश्वरः बिजापुरे प्रसिद्धं राजेश्वरी गायकवाड राजा अधिकम् ईश्वरी राजेश्वरी किं भवति आ अथवा आ ई अधिकम् ई ए भवति राजा अधिकम् ईश्वरी राजेश्वरी राजा अधिकम् ईश्वरः राजेश्वरः इति भवति स्पष्टं लिखन्तु अनन्तरं आ अधिकम् ई पश्यामः मार्जयामि अहम् इदानीं मार्जयामि अग्रे आ अधिकम् ई पश्यामः अग्रे पश्यामः सी स्थापयामः एतदपि मार्जयामि आ अधिकम् इ किं भवति ए भवति आ नाम लता सीता इत्यादिकं भवन्तः वक्तुं शक्नुवन्ति महा अधिकम् इन्द्रः किं भवति महा अधिकम् इन्द्रः आ अधिकम् ई ए भवति महेन्द्रः महेन्द्रः महीन्द्रः मही अधिकम् इन्द्रः महीन्द्रः सवर्णदीर्घसन्धिः भवति महा अधिकम् इन्द्रः महेन्द्रः गुणसन्धिः भवति अनन्तरम् एतत् पश्यामः यदि आ अधिकम् ई किं भवति ए भवति मम नाम एव महा अधिकम् ईशः किं भवति महेशः महा अधिकम् ईशः महेशः अत्रापि गुणसन्धिः भवति पुनरेकवारं पश्यन्तु अ अथवा आ अधिकम् इ अथवा ई समाने सति परे सति ए भवति अवर्णस्य इकारः परे ए भवति अवर्णस्य ईकारे परेपि ए भवति आवर्णस्य इकारे परे ए भवति आवर्णस्य ईकारे परे ए भवति अंडरस्टैंड द last letter of the first word should end with a or a. The first letter of the second word should start with e or e. Then in place of a and e it becomes a. This is the examples for guna sandhi. This is called guna sandhi. Is it clear? There are 4 probabilities are there. A plus e a, a plus e a, a plus e a, a plus e a. Is it clear? We will learn many examples. For examples, Ganeshaha, Sureshaha, Umeshaha. These are all the things you will get examples. There is another one also. Now E over. Shall I rub? Please note down. Keep it in the mind. I will tell you the next set. Next set of Guna Sandhi.
Next set of Gunasandhi, what we have learnt is that if A, only A meeting, then it is becoming Savarna Dirgha Sandhi. If A and A meets with E, that is becoming A, that is a Gunasandhi. If the same A and A meets U and U, then what it will become? It will become O. A and U is becoming O. Shall we see the examples? It means that A or A adhikam U or U samanam O bhavati. Katham O bhavati? Idanim pashyamah. Again we will see A plus U. A plus U. It becomes O. Surya plus Udayaha. Here A is there and here U is there. In place of A plus Kshamyata, A plus U, atra kim bhavati? O bhavati. Katham bhavati? Suryodayaha. If you are getting how it is coming, little confusion, I will give you para plus upakaraha. See here A is there, here U is there, it is becoming paropakaraha. Para adhikam upakaraha paropakaraha iti bhavati. Evameva B. A adhikam U samanam U. Avagatam? A adhikam U. O. अवगतं कथं भवति? महा अधिकम् उत्सवः किं भवति? महोत्सवः. पश्यन्तु उ अधिकम आ किं भवति? महोत्सवः इति भविष्यति. महा अधिकम उत्सवः महोत्सवः इति भवति. अनन्तरं आ अधिकम ओ क्षम्यताम् आ अधिकम उ. इदानीं आ अधिकम उ इति पश्यामः. लिखितवन्तः? If you want time, please note down. That is paradikam upakaraha paropakaraha. Suryadikam udayaha suryodayaha. Idanim a adikam u anantaram a adikam u iti pashyamaha. See, what can we see? The see a plus u, and here you will see bhantah jananti o eka
अधिकम ऊन ऊनविंशतिः एक अधिकम ऊनविंशतिः एकोनविंशतिः अ उ ओ भवति अ अधिकम उ ओ भवति एवमेव वयं पश्यामः आम् अधिकम उ समानम ओ भवति आ अधिकम उ समानम ओ भवति अगेन महान् अधिकम ऊर्मिः ऊर्मिः नाम भूमिः महा अधिकम ऊर्मिः महा अधिकम ऊर्मिः महोर्मिः महा अधिकम ऊर्मिः महोर्मिः इति भवति। अद्य वयं ज्ञातवन्तः गुणसन्धिः कदा भवति अ अथवा आ वर्णस्य इ अथवा ई वर्णे परे ए भवति अ अथवा आ वर्णस्य उ अथवा उ वर्णे परे ओ भवति आ वर्णस्य रु वर्णे परे किं भवति इति वयं श्वः कक्षायां पश्यामः अथवा समयः अस्ति चेत् अद्यैव पश्यामः। इदानीं समयः समाप्तः अस्ति। अग्रिमकक्षायाम् आ अधिकम् आवर्णस्य रुवर्णे किं भवति इति वयं ध्यानेन पश्यामः। ध्यानेन लिखन्तु। अग्रे बहूनि उदाहरणानि आगच्छन्ति, तदा तदा वयम् उदाहरणानुसारेण सन्धिच्छेदं वा सन्धिं वा करिष्यामः। भवतु शुभदिनं, भवतु अनुदिनं। धन्यवादः।